वेणुगानवर्णनं त्वद्वपूर्णवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुतात्मकं वीक्ष्य सम्मुहुरन्वहं श्रियः मन्मदोन्मदितमानसः क्रमाद् तद्विलोकनरदास्तदस्तदः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरदः त्वद्विलासकथे अभिरेमिरे काननादमिदवान् भवान् अपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्तिदः प्रत्यपूरयद वेणुनालिकां मारबाणदुदकेजरीकुल्लं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामभिप्रभो व्यजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्जलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्गभवदङ्गदर्शिनीः केजरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमदरामृतं कदा वेणुभूक्तरसशेषमेकदा दूरतो पदकृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्तमङ्गनाः चित्तयो निजनितादनुग्रहाद् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढदाम् रागस्तावज्जायते हि स्वभावाद् मोक्षोपायो यत्नदस्यानव स्याद् तासां त्वेगं तद्वयं लब्धमासीत् भाग्यं पाहि मां मारुतेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द।